माझ्या आनंदात सहभागी झाल्याबद्दल थँक्यू। तर मी फर्स्ट तालुका लेवलला केले, त्यात पण फर्स्ट आले, सेकंड डिस्ट्रिक्ट लेवलला केले, त्यात पण फर्स्ट आले, आणि नंतर स्टेट लेवलला केले, त्यात पण फर्स्ट आले। पण टॉपिक जरा वेगळं होतं, पण मी स्टेट लेवलचं टॉपिक सांगते। ओम श्री कृष्ण परमात्मने नमो नमः। अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। सर्वेभ्यां हरि ओम नमो नमः। अहं श्रद्धा आपटे, अहं तुंगल स्वतंत्र विज्ञान पदवी पूर्व विद्यालये पठामि। वसुधैव कुटुम्बकम्, वसुधैव कुटुम्बकम् सनातन धर्मस्य मूल संस्कारः विचारधारा अस्ति, यः महाउपनिषद साहित्येषु अनेकेषु ग्रन्थेषु दृश्यमानः अस्ति। अस्य अर्थः पृथ्वी परिवारः, वसुधा एव कुटुम्बकम्। एतत् वाक्यं भारतीय संसदस्य प्रवेशद्वारम् अपि अलङ्करोति। तथा च विश्वकतायाः मानवतायाः च मूल्यानां प्रचारः कुर्वन् महत्वपूर्णस्य धार्मिक सामाजिक सन्देशस्य प्रतीकं भवति। कृष्णः वदति अयं बदुरयं नीत गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। इदानीं वयं भगवद्गीतातः सार्वभौमिक भ्रातृत्व विषये चर्चा कुर्मः। भगवद्गीतायां सार्वत्रिक भ्रातृत्वस्य अवधारणायां वा सर्वे जीवाः एकाः सन्ति। तेषां प्रति करुणाः, आदरः, दया, आशा, करुणाः इत्याद्याः विषयाः अस्ति। इदानीं भगवद्गीतातः सार्वभौमिक भ्रातृत्वस्य उपदेशः अत्र अन्तर्भवति। नानात्वे एकतां दृष्ट्वा सच्चिदानन्दयोगी सर्वभूतेषु आत्मानं सर्वेषां भूतानां समानव्यवहारः जाति न कृत्वा ईश्वरः सर्वेषां प्रति समानरूपेण दयालुः अस्ति। एकता चैतन्यस्य संवर्धनम्। प्रत्येकं हृदये ईश्वरः निवसति। सर्वे भूताः सम्बन्धाः सन्ति। जनाः परेभ्यः सहानुभूतिपूर्वकम् आदरपूर्वकं व्यवहारं कुर्वन्तु इति। अन्तर्राष्ट्रीयसम्बन्धः। अन्तर्राष्ट्रीयसम्बन्धस्य सन्दर्भे इदं वाक्यं राष्ट्रेषु कूटनीतिस्य सहकार्यस्य शान्तिपूर्ण सहजीवनस्य च महत्वरूपेण कार्यं करोति। कूटनीतेः विदेशनीतेः मार्गदर्शन सिद्धान्तरूपेण अस्य उपयोगः कर्तुं शक्यते। कृष्णः नवमोऽध्यायस्य 11 श्लोके उक्तवान् सर्वयोनेषु कौन्तेयः मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिम् अहं बीजप्रदः पिता इति। भगवद्गीतायां न केवल सार्वत्रिक भातृत्वस्य अपितु सार्वत्रिक समानता, आशा, करुणा, दया इत्याद्याः अनेकाः सुन्दराः श्लोकाः सन्ति। उदाहरणार्थं मया ततमिदं सर्वं जगद्व्यक्तो मूर्तिनाः मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः। एकदा कृष्ण परमात्मः अर्जुनं प्रति उक्तवान् यत् जगति सर्वस्य एकमेव अस्तित्वं वर्तते। सर्वेषाम् अन्ते एकमेव जीवनम् अस्ति। आवश्यकमेव अनेकानि सामाजिक बाधानि भङ्गयति, परन्तु अन्ते शान्तिः एव सर्वोत्तमः विकल्पः भविष्यति। अहिंसायाः अनन्तरं कुत्र गमिष्यसि? द्वेषस्य पश्चात् कुत्र गमिष्यसि? सर्वं रक्तपातं कृत्वा कुत्र गमिष्यसि? यदा वयं सर्वेण एकेन सह सम्बन्धाः स्म, तदर्थं वयं जाति न करणीय। अस्य शार्दूलः श्रीकृष्णः आवाम् उत्तम मार्गदर्शनः दार्शयति। वयं सर्वे वसुधैव कुटुम्बकस्य सदस्याः। स्वयं कृष्णः उक्तवान् 14 अध्यायस्य 11 श्लोके यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे इति उक्त्वा विरामामि। कृष्णं वन्दे जगद्गुरु, वन्दे संस्कृतमातरं, जयतु भारताम्बिका।